श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते मङ्गले महाविष्णोराज्ञे प्रवर्तमानस्याद्य ब्रह्मणादिकाभ्येश्वरागमे प्रथमादिन्दो श्री कावेर्या मध्यप्रदेशे स्वगृहे लक्ष्मीवाक्य समस्तदेवता ब्राह्मणा हरिहर गुरुचरणसन्निधोऽस्मि हरकचन्द्र प्रभाति षष्ठिसंवत्सराणां जय श्री शोभकृतरामसमितिरक्षणाने निजश्रावणमासे कृष्णपक्षद्वितीयामासुकायां भानुवासरक्षपात्रे शुभयां शिवायुधो श्रीमान् सिद्धागोत्रोद्भवस्यां उदरकलगोत्रोद्भवस्य आरवलिचित्याङ्गनां वेङ्कटसुब्बारावनामदेवस्य धर्मपत्न्याः अलिवेलुनाम्नीं समुद्रकस्य सुधाकरनामदेवस्य धर्मपत्न्याः वासवी नाम्नीं साई प्रफुल्ल नामदेवस्य सुनील कुमार नामदेवस्य अद्वितीय नाम्नीं सहकुटुम्बानां చెప్పండి మామ अस्माकं सहकुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं सत्सन्तान योग्यता सिद्ध्यर्थं मम गृहे धनकनक वस्तुवाहन अष्टैश्वर्य प्राप्त्यर्थं परम्पराः वंशे अनुकूल्यता शुभफल सिद्ध्यर्थं मम वंशाभिवृद्ध्यर्थं मम वृत्ति व्यापार अनुग्रह दिनदिन फल सिद्ध्यर्थं स्थिरलक्ष्मी निवास सिद्ध्यर्थं मम गृहे धनकनक वस्तुवाहन फल सिद्ध्यर्थं मम जन्मराशि वशातु नामराशि वशातु जन्मांश वशातु अनुजन्म वशातु वर्गांश वशातु लग्नहोर भोक्तान वशान्तु मम ये ये ग्रहाः अरिष्ट स्थानेषु स्थिताः तैस्तै करिष्यमान आगाम वर्तमान वर्तिष्यमान सकलविध ग्रहबाध निवारणार्थो मम गृहे सकलविध सन्मङ्गल अवाप्त्यर्थं मम शीघ्रमेव शुभफल आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं ईप्सितार्थ शुभफल अवाप्त्यर्थं श्री शुभ समये मंगलापूर्वक मंगलाचार्य प्राप्त्यर्थो मम गृहे श्री उमासहित वीरवेंकट सत्यनारायण स्वामी देवता मुद्दिश्य श्री उमासहित वीरवेंकट सत्यनारायण स्वामी देवता प्रीत्यर्थं यावतु कल्पोक्त प्रकारेण स्कान्दपुराण अंतर्गत पुराणोक्त प्रकरण सिद्ध्यर्थो पंचम अध्यायपूर्वक संपूर्ण व्रत फल अवाप्यर्थं आदौ व्रत संकल्पेन निर्विघ्नेन परिसम अवाप्यर्थो श्री महागणाधिपति पूजांच करिष्ये। నమస్కారం చేసుకోండి. దీనికి గంధం రాసి కుంకుమ ముడి పెట్టాలి. కలశిశ్చముఖే విష్ణుకంఠే రుద్రసమాశ్రితः మూలే రుద్రసదా బ్రహ్మాదేవాసురాः ఉక్షోదసాగరా సర్వసంపత్తిభావసుందరా ఋగ్వేదాచతుర్వేదः సామవేదోऽప్యర్వణः అంగైశ్చితాः సర్వే కలశాంబుసమాశ్రితాः ఆర్భజే విధామది పవిత్రే ప్రసిద్ధితే।